नमस्कारः सुप्रभातम्। अद्यतनी वार्ताः। महाकालमन्दिरे आरतीसमये अग्निः प्रज्वलितः। मध्यप्रदेशस्य उज्जयिनी स्थितः महाकालमन्दिरे आरतीसमये अग्निना भृशं दग्धाः 4 पुरोहिताः चिकित्सायै इन्दोरनगरं प्रेषिताः। अस्याः घटनायाः अनन्तरं चिकित्सकाः उज्जयिनी जिला चिकित्सालयं विलम्बेन प्राप्तवन्तः। अस्य कारणात् जनानां मध्ये असन्तुष्टिः अभवत्। मन्दिरे अग्निना पुरोहिताः पाण्डाः सेवकाः च सहिताः 13 जनाः दग्धाः अभवन्। लोकसभा प्रार्थिपत्रं न लब्धमिति कारणेन विषपानं कृतम्। लोकसभा निर्वाचनम् आगतम् अभ्यर्थिनां सूची घोषणा आरब्धा अस्ति। एतस्य विषये राजनैतिककोलाहलः अभवत्। अत्रान्तरे लोकसभा प्रार्थिपत्रं न प्राप्य उपविष्टः एकः सांसदः कीटनाशकानि खादित्वा आत्महत्यां कर्तुं प्रयतितवान्। एतादृशी दुर्लभा घटना तमिळ्नाडुराज्ये अभवत्। सः 76-वर्षीयः सांसदः अस्ति। होलीदिने वर्षस्य प्रथमं चन्द्रग्रहणम्। अस्मिन् वर्षे प्रथमं चन्द्रग्रहणम् अभवत्। मार्च मासस्य 4 दिनाङ्के सोमवासरे खण्डग्रासचन्द्रग्रहणम् आसीत्। दोलपूर्णिमा तिथौ इदं चन्द्रग्रहणम् अभवत्। ज्योतिषीणां मते होल्यां चन्द्रग्रहणसन्धिः प्रायः 100 वर्षेभ्यः अनन्तरं पतति। भारतवर्षे अस्य चन्द्रग्रहणस्य प्रभावः नासीत्। मई मासस्य 5 दिनाङ्के नीट् परीक्षा। वैश्विकस्तरस्य चिकित्सा पाठ्यक्रमेषु प्रवेशार्थं नीट् परीक्षा मई मासस्य 5 दिनाङ्के भविष्यति। अस्मिन् वर्षे नीट् परीक्षायाम् उपस्थिताः भवितुं 23,81,033 छात्राः स्वनाम पञ्जीकरणं कृतवन्तः। ओडिशाराज्यस्य प्रायः 65,000 छात्राः स्वनामानि पञ्जीकृतवन्तः। पाकिस्तान देशः भारतेन सह व्यापारस्य व्याकुलितः अस्ति। समीपस्थ पाकिस्तानः भारतेन सह व्यापारसम्बन्धं स्थापयितुं रुचिं प्रकटितवान्। पाकिस्तानस्य विदेशमन्त्री इशाक् दारः लण्डन् नगरे पत्रकारसम्मेलने एतां सूचनां दत्तवान्। दारस्य मते पाकिस्तानी व्यापारिणः भारतेन सह व्यापारम् आरब्धुम् इच्छन्ति। गौतम अदानी शीघ्रमेव दूरसञ्चारम् उद्योगे प्रविशति। भारतस्य सर्वाधिक धनवान् व्यापारी गौतम अदानी शीघ्रमेव दूरसञ्चार उद्योगे प्रवेशं कर्तुं गच्छति। अदानी इदानीं दूरसञ्चारसेवासु मुकेश अम्बानी इत्यस्य रिलायन्स जियो इत्यनेन सह स्पर्धा कर्तुं गच्छति। गौतम अदानी इत्यस्य अन्तर्जालसेवाविपण्यां प्रवेशस्य चर्चा देशे सर्वत्र प्रचलति। होली समागमे कांग्रेस नेतॄणां परस्परयोः संघर्षः। रविवासरे नवदिल्लीनगरस्य फरीदाबाद नगरे होली समागमस्य समये कांग्रेस नेतॄणां परस्परं संघर्षः अभवत्। अपमानेन आरब्धं वार्तालापं ताडनपर्यन्तं च प्रवृत्तम्। आश्चर्यं यत् सम्पूर्णं नाटकं पूर्वमन्त्री कांग्रेस अनुशासन समितेः अध्यक्षस्य च महेन्द्र प्रतापस्य सन्निधिः एव भवति स्म। IPL क्रीडायाः पूर्णकार्यक्रमः प्रकाशितः। भारते क्रिकेट् नियन्त्रणमण्डलेन टाटा IPL 24+200 इत्यस्य सम्पूर्णकार्यक्रमः प्रकाशितः अस्ति। अन्तिमक्रीडा मई 26 दिनाङ्के चेन्नईनगरे भविष्यति। 13 नगरेषु 74 मेलनानि भविष्यन्ति। इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।